सीता स्वाहा, ओम द्रौपदी स्वाहा, ओम कुंती स्वाहा, ओम रूपकन्या स्वाहा, ओम सत्यभामाय स्वाहा, ओम यम्बुवती स्वाहा, ओम नग्नजिते स्वाहा, ओम लक्षणाय स्वाहा, ओम कालिंदे स्वाहा, ओम भद्राय स्वाहा, ओम मित्रबिंदाय स्वाहा, ओम श्रीदान्य स्वाहा, ओम सुदान्य स्वाहा, ओम स्त्रगो कृष्णाय स्वाहा, ओम लवंगाय स्वाहा, ओम अर्जुनाय स्वाहा, ओम वासुदान्य स्वाहा, ओम विशालाय स्वाहा, ओम सुबलाय स्वाहा, ओम श्रीरामाय स्वाहा, ओम श्रीकृष्णाय स्वाहा, ओम नर्मसुखिभ्यो स्वाहा, ओम प्रिय नर्मसुखिभ्यो स्वाहा, ओम सहचरेभ्यो स्वाहा, ओम सर्वगोपालेभ्यो स्वाहा, ओम नंदाय स्वाहा, ओम उपनंदाय स्वाहा, ओम सदानंदाय स्वाहा, ओम महानंदाय स्वाहा, ओम शुभानंदाय स्वाहा, ओम प्राणानंदाय स्वाहा, ओम प्रभूति स्वाद्रं स्वाहा, ओम श्री गुरुवे स्वाहा, ओम सर्वे महंत गुरुभ्ये स्वाहा, ओम चैत गुरुभ्ये स्वाहा, ओम वर्षभानिभ्ये स्वाहा, ओम गांधर्विके स्वाहा, ओम कृतिका देव्यै स्वाहा, ओम श्री कृष्ण प्रिये स्वाहा, ओम सर्वेश्वरी श्री क्लीं श्री वृंदावन शिवाधिकार पदे स्वाहा, ओम श्री ह्रीं तुभ्यं स्वाहा, श्री राधिका वै स्वाहा, ओम कृष्ण वै सच्चिदानंद स्वाहा, ओम कृष्णादि पुरुष स्वाहा, ओम कृष्ण पुरुषोत्तम स्वाहा, ओम कृष्ण हौ कर्मादिमूलं स्वाहा, कृष्ण सर्वकार्य स्वाहा, कृष्ण काशनादृशमुख प्रभुज स्वाहा, ओम कृष्ण नादिनी स्वाहा, तस्मिन् যন্ত্র অন্তর্বাজে स्वाहा, ইয়ান মঙ্গলং তন বলভতে কৃতি स्वाहा, ক্লীং কৃষ্ণায় গোবিন্দায় বাসুদেবায় নারায়ণ জনার্জনায় स्वाहा, কেশবায় स्वाहा, নারায়ণায় स्वाहा, মাধবায় स्वाहा, গোবিন্দায় स्वाहा, বিষ্ণবে स्वाहा, মধুসূদনায় स्वाहा, ত্রিবিক্রমায় स्वाहा, বামনায় स्वाहा, শ্রীধরায় स्वाहा, ঋষিকেশায় स्वाहा, পদ্মনাভায় स्वाहा, দামোদরায় स्वाहा, ললিতায় स्वाहा।